यतो हि किञ्चित् वैपरीत्यं जातं तत्र मुख्य अतिथि रूपेण अस्माकं मध्ये उपस्थिता सन्ति जर्मनी देशस्थस्य लाइप्ज़िग विश्वविद्यालयस्य भारतीय भाषा विभागस्य प्रोफेसर सदानंद दास महोदया तान् अहम् अनुरुन्धे यत् मुख्य अतिथि उद्बोधनेन अस्मान् उपकुर्वन्तु मान्यमान्याः प्रोफेसर सदानंद दास महोदयः सदानंदयुक्ता भवन्ती हदास जयंती प्रभावा येषां च विश्वे कथं देवभूमो प्रणीतं च काव्यं कलाशास्त्रयुक्तं वदन्ति प्रकृष्टं मान्यमान्याः प्रोफेसर सदानंद दास महोदयः नमो नमः। केदारं तुंगनाथं च रुद्रनाथं तथैव च मध्यमहेश्वरं कल्पेश्वरं भूयो नमाम्यहम्। केंद्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरस्य पंचाब्द पूर्ति समारोहेस्मिन् जर्मनी देशात् भागं गृहीत्वा नितरां मोदते मे मनः। रघुनाथ कीर्ति परिसरस्य अध्यक्ष वर्याः प्रोफेसर वनमाली विश्वाल महाभागाः एतस्य समारोहस्य एतस्याः त्रिदिवसीय अंतरराष्ट्रीय अंतर्जालीय संगोष्ठ्याः मुख्य वक्त्री प्रोफेसर जया तिवारी महाभागा, विशिष्ट वक्ता डॉक्टर हरिश्चंद्र गुरुरानी महाभागा, सारस्वत वक्ता डॉक्टर प्रफुल्ल गढ़वाल गढ़पाल महाभागा, संयोजका डॉक्टर अनिल कुमार महाभागा, अपि च डॉक्टर कृपा शंकर शर्मा महाभागा, रघुनाथ कीर्ति परिसरस्य सर्वेपि प्राचार्याः विद्वांसः, साहित्य विभागस्य प्रमुखाः सर्वेपि विद्वांसः प्राचार्याः सर्वेभ्यो भूयांसि नमांसि। महतः प्रमोदस्य अयम् अवसरः यत् जर्मनी देशात् अहम् भवद्भिः सह एतस्मिन् कार्यक्रमे भागं गृह्णामि। एतस्य कृते मह्यम् अवसरः प्रदत्तः, अतः प्राचार्येभ्यः श्रीमद्भ्यः वनमाली विश्वाल महाभागेभ्यः अहम् मम कृतज्ञतां ज्ञापयामि। रघुनाथ कीर्ति परिसरस्य पंचाब्द पूर्ति समारोहः सम्प्रति परिपाल्यते इति निशम्य महान् प्रमोदः जायते। तत्र परिसरः पञ्चवर्षीयः सञ्जातः, अग्रेपि एवं प्रकारेण तत्र सर्वैः प्राचार्यैः सर्वैः विद्वद्भिः अयं परिसरः अग्रे नेतव्यः इति अहं कामये। अद्यतनविषयः भवति संस्कृतसाहित्ये काव्यशास्त्रे च उत्तराखण्डस्य अवदानम्। उत्तराखंड राज्यम तो भारतस्य मूर्धन्यभूतं राज्यम वर्तते। तत्र अनेकानि वैभवानि सन्ति। तत् राज्यम सर्वथा सर्वैः बहुविधैः विद्याभिः बहुविधैः ज्ञानैः पूर्णं वर्तते। तत्र एतस्मिन् समारोहे ये अन्ये विद्वांसः वर्तन्ते ते एतस्मिन् प्रसंगे विस्तरशः चर्चयिष्यन्ति, किन्तु अहं केवलं अद्य एकस्य नूतनस्य काव्यस्य उपरि किञ्चित् संक्षिप्त रूपेण भवतां पुरतः वदिष्यामि इति मनसि विचिन्त्य अत्र अहम् उपस्थितः। प्रायः भवन्तः सर्वे जानन्ति भवतां प्राचार्यैः
निदेशक वर्यैः प्रोफेसर वनवाली विश्वाल महोदयैः एकं नूतनं खंडकाव्यं संप्रत्येव तैः विद्वद्भिः विरचितं तस्य नाम भवति केदारायणम्। केदारायणम् इदं खंडकाव्यमस्ति। एतत् खंडकाव्यं पञ्चखण्डात्मकं खंडकाव्यं भवति। तत्र पञ्चसप्तत्यधिक पञ्चशत श्लोकाः श्रीमद्भिः विश्वाल महाभागैः सुसज्जिताः विरचिताश्च। तत्र प्रथमखण्डः भवति प्रस्तावनात्मकः, द्वितीयः खण्डः भवति भारतवैभवात्मकः, तृतीयः खण्डः भवति उत्तराखण्डवैभवात्मकः, चतुर्थः खण्डः भवति पञ्चकेदारमहात्म्यपरकः, अपि च पञ्चमः खण्डः भवति केदारनाथमहात्म्यपरकः। एवं प्रकारेण पञ्चखण्डात्मकं खण्डकाव्यमिदम् अतीव सुशोभनं भवति। एतत् काव्यं पठित्वा मनसि आयाति यथा रामायणम् आदिकाव्यं रामस्य चरितं विवृणोति तथैव कविः आदिकवेः वाल्मीकेः पन्थानम् अनुसृत्य केदारनाथस्य चरितम् अत्र एतस्मिन् खण्डकाव्ये विवृणोति। अहं मन्ये खण्डकाव्यमिदम् आधुनिककालस्य काव्यलेखनपरम्परायां नूनं विशिष्यते। यथा रामायणं बहुशः अनुष्टुप् छन्दसा लिखितं, तथैव कविः अत्रापि सर्वत्र अनुष्टुप् छन्दः प्रयुङ्क्ते। अतः सम्पूर्णं काव्यमिदम् अधीत्य ज्ञायते यत् कविः उत्तराखण्डराज्यविषये विस्तरसः जानाति। सम्पूर्णेऽस्मिन् राज्ये बहुत्र बहुशः भ्रमणं पर्यटनं च कृतवान् इति। न केवलं पर्यटनदृष्ट्या अपि तु सांस्कृतिकदृष्ट्या काव्यदृष्ट्या इदं काव्यम् अतीव महत्त्वं भजति। यथा भवन्तः जानन्ति, सम्प्रति आचार्यैः अपि उक्तं यत् उत्तराखण्डराज्यं देवभूमिः इति महाकविना कालिदासेन अपि कुमारसम्भवे प्रतिपादितं। यथा तैः उक्तं, मनीषितः सन्ति गृहेषु देवतास्तपः क्व वच्ये क्वच तावकं वपुः। अपि च अन्यस्मिन् श्लोके कालिदासः वक्ति, दिवं यदि प्रार्थयसे वृथा श्रमः पितुः प्रदेशास्तव देवभूमयः। अतः तत्र न कस्यापि वैमत्यम् अस्ति यत् उत्तराखण्डराज्यं देवभूमिः। अतः सम्प्रति भवद्भिः सह एतस्यां देवभूमौ भवद्भिः देवतुल्यैः विद्वद्भिः सह जर्मनी देशात् संयुज्य अहम् आत्मानं धन्यं मन्ये। एतस्मिन् यथा मया पूर्वम् उक्तं यत् एतस्मिन् काव्ये कविमहोदयेन एतेषु पञ्चसु खण्डेषु उत्तराखण्डराज्यस्य प्रसङ्गे विविधेषु प्रसङ्गेषु कविमहोदयैः चर्चा कृता, विस्तरसः चर्चा कृता। तत्र प्रस्तावनात्मकः प्रथमः खण्डः भवति यत्र मङ्गलाचरणे पञ्चकेदाराणां तैः स्तुतिः प्रस्तुता। तत्र प्रस्तावनायामपि केचन श्लोकाः तत्र ग्रथितः। ततः परं द्वितीयखण्डे भारतवैभवात्मकः यः खण्डः, तस्मिन् खण्डे भारतस्य तीर्थानां प्रशस्तिः कविना कृता वर्तते। न केवलम् उत्तराखण्डस्य अपि तु समग्रस्य भारतस्य यानि तीर्थस्थानानि वर्तन्ते तेषां सर्वेषां तीर्थस्थानानां प्रस्तुतिः तत्र कृता। ततः परं भारतस्य
प्रमुखानि यानि शैवपीठानि वर्तन्ते द्वादश ज्योतिर्लिङ्गानि वर्तन्ते तेषां विषये अपि तत्र कविमहोदयेन सम्यक् प्रस्तुतिः कृता वर्तते। ततः परं तृतीयः यः खण्डः वर्तते उत्तराखण्ड वैभवात्मकः खण्डः, तस्मिन् खण्डे उत्तराखण्डस्य विषये तैः विस्तरशः चर्चा कृता। तत्र उत्तराखण्डस्य तीर्थपर्वतं महत्त्वं किम् अस्ति तद्विषये तैः प्रतिपादितम्। उत्तराखण्डस्य जलवायुः, उत्तराखण्डस्य प्राकृतिकसम्पदः, उत्तराखण्डस्य ग्राम्यक्षेत्राणि, ततः परं कृषिक्षेत्राणि, खाद्यपेयानि, जनजातयः, लोकसंस्कृतिः, उत्तराखण्डस्य आभूषणानि, वेशभूषाः, लोकसाहित्यं, तत्रापि उत्तराखण्डस्य लोकनृत्यानि, लोकनाट्यानि, एवं लोकगीतानि, वाद्ययन्त्राणि, लोकशिल्पकलाः, लोकचित्रकलाः, भाषास्तत्सम्बद्धानि क्षेत्राणि च, एवं सर्वेषु विषयेषु कविभिः विस्तरशः तत्र चर्चा प्रतिपादिता। तत्र उत्तराखण्डस्य सीमान्तक्षेत्राणि कानि वर्तन्ते, राज्यस्य प्रतीकानि कानि वर्तन्ते, यथा राज्यस्य पशुः, राज्यस्य पक्षी, राज्यवृक्षः, राज्यपुष्पम्, उत्तराखण्डस्य देवभूमित्वं यथा कालिदासेन प्रतिपादितं तथा अत्रापि कविना प्रतिपादितं वर्तते। ततः परं उत्तराखण्डस्य पञ्चप्रयागः, एतस्मिन् प्रसङ्गे पञ्चशब्दस्य महत्त्वमपि कविभिः तत्र प्रतिपादितं, यथा तत्र पञ्चप्रयागः वर्तन्ते, पञ्च केदाराः वर्तन्ते, भारतेपि पञ्च काशीनां संस्थिति विषये कविः अत्र प्रस्तौति। तत्र ततः परं हिमालयस्य पञ्चखण्डाः ये वर्तन्ते तेषां विषये अपि कविः अत्र विवृणोति। ततः परं चत्वारि धामानि यानि सन्ति भारतस्य तेषां विषये अपि कविः चर्चयति। एवं प्रकारेण पञ्च केदाराणां पृष्ठभूमिम् अपि कविः वर्णयति। तत्र काशीद्वयं यथा वर्तते गुप्तकाशी उत्तरकाशी, तयोः महत्त्वमपि कविः अत्र प्रतिपादयति। एवं प्रकारेण उत्तराखण्डस्य ये वैभवाः वर्तन्ते, ये पर्वताः वर्तन्ते, ये नद्यः वर्तन्ते, एवं सर्वेषु प्रसङ्गेषु कविः एतस्मिन् खण्डकाव्ये सम्यक् रूपेण प्रतिपादयति। पुष्पोद्यानानि यानि सन्ति, शिवालयाः ये सन्ति, सर्वेषु प्रसङ्गेषु कविः अत्र चर्चयति। अतः इदं खण्डकाव्यम् आधुनिके काले अहं मन्ये एकं महत्त्वपूर्णं खण्डकाव्यं वर्तते। ततः परं चतुर्थे खण्डे कविः तस्य केदार खण्डस्य महात्म्यमपि तत्र विवृणोति, तेषां पृष्ठभूमि विषये अपि चर्चयति। ततः परं पञ्चमे खण्डे केदारनाथ महात्म्यम् अपि अत्र सम्यक् रूपेण प्रतिपादयति, न केवलं पर्यटनदृष्ट्या, न केवलं सांस्कृतिकदृष्ट्या, अपि तु पौराणिकदृष्ट्या कविः एतानि प्रसङ्गानि तत्र उत्थापयति। विविधेभ्यः ग्रन्थेभ्यः उदाहरणश्लोकान् अपि चर्चयति, विविधेषु पुराणेषु यथा लिङ्गपुराणे, वामनपुराणे, पद्मपुराणे, कूर्मपुराणे, सौरपुराणे, ब्रह्मवैवर्तपुराणे, शिवपुराणे, स्कन्दपुराणे, एवम् एतेषु पुराणेषु केदारमहात्म्यविषये यत् वर्णितं तद्विषये अपि कविः अत्र प्रतिपादयति। केदारखण्डस्य वैज्ञानिकी मान्यता कीदृशी वर्तते तद्विषये अपि लिखति। मन्दिरस्य निर्माणस्य इतिहासप्रसङ्गे अपि कविः चर्चयति। तत्र केदारपरिसरीयाः ये पार्श्वदेवताः तासां विषये अपि कविः लिखति। एवं तत्र यानि कुण्डानि सन्ति, अमृतकुण्डं, रेतसकुण्डं, गौरीकुण्डम्, एवं विविधानि कुण्डानि, तेषां विषये अपि कविः अत्र विवृणोति। अतः कविः केदारखण्डस्य विषये
उत्तराखंडस्य यद् वैभवमस्ति तद् विषये विस्तरशः एतस्मिन् काव्ये सम्यक् रूपेण प्रतिपादयति। अतः अहम् चिन्तयामि इदं खंडकाव्यं न केवलं अस्माभिः पठनीयम् अपि तु न केवलं उत्तराखंडस्य अपि तु संपूर्णस्य भारतवर्षस्य विविधानां विश्वविद्यालयानां विद्यालयानां महाविद्यालयानां पाठ्यक्रमेषु अपि इदं खंडकाव्यं भवेत्, येन सर्वे विद्यार्थिनः उत्तराखंड विषये सम्यक् ज्ञानं प्राप्नुयुः। एवं प्रकारेण इदं खंडकाव्यम् अतीव महत्वपूर्णम् अस्ति। अहं चिन्तयामि अत्र इदानीं मम कालः स्वल्पः अस्ति, इतः परं मम कक्षाः अपि भविष्यन्ति, अतः किञ्चित् संक्षिप्य इदानीं अहं विरमामि। तस्मात् कारणात् एव भवतां पूर्वम् उपस्थिति अहम् अवगच्छामि। भवद्भ्यः सर्वेभ्यः कोटिशो धन्यवादान् विहाय विरमामि। नमो नमः। नमो नमः। नमो नमः।